श्री शनि स्तोत्रम्। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ओम शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च
वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापसंवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकूरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च
वाप संवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। ॐ शनश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्योऽकुरधर्मज्ञो नीलवर्णो जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वाप संवन्तर्दशासु च। इति श्री शनैश्चरस्तोत्रम् सम्पूर्णम्।